गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरु परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः संन्यासजीवनात् शक्ति संचयह भवति श्री भक्तान् पश्यत सांसारिक जीवने मानसिक शक्तेह व्यर्थव्ययह भवति किंतु यदा संसारी सन्यास जीवनं करोति तदा पूर्व वृथा व्ययिता शक्ति पुनः संचिता भवति आदिम जन्म पितृभ्यां दत्तं भवति द्वितीय जन्म उपनयन समये भवति सन्यास जीवने पुनः एकवारं जन्म भवति स्त्रीविषयकासक्तिः मनुष्यम् अधोगतिं प्रापयति स्त्रीविषयकासक्तिः मनुष्यं भगवद्विमुखं करोति श्वः अधोगतिं प्राप्नुवन्नस्ति इति तेन ज्ञातुमेव न शक्यते ಕದಚಿತ್ ಅಹಂ ಶಕಟೆ ಉಪವಿಶ್ಯ ದೂರ್ಗಾಸ್ ಪ್ರವಣೆ ಮಾರ್ಗೇ ಗ್ಚನ್ನಸ್ ಮಂಚದಿ ನಾತು ಶಕಟ ದೂರ್ಗ ಅಂತ ಯದ ಅಗತ್ ತದನಂತರ ಮತ್ತೆ ಅಹಂ ಆಗತವಾನ್ ಅಸ್ಮಿ ಇತಿ. ಅಹೋ ಸ್ತ್ರೀಯ ಪುರುಷಾನ್ ಸ್ವಮೋಹಾಲಿ ಕ್ಯಾಪ್ಟನ ವದತಿ ಮಮ ಪತ್ನಿ ಅತೀವ ಉತ್ತಮ ವಿವೇಕೀ ಇ ಭೂತೇನ ಯಹ ಭೂತ ಯತಿ ಸಹ ಸ್ವೂ ಗ್ರತವಸ್ತಿ ನಾನ್ ಸಹ ಅಹಂ ಸುಖೇನ ಅಸ್ಮಿ ಸುಖ ವದತಿ ಸ್ತಬ್ ಭೂತ್ ಶೃಣ್ವಂತ ಸಂತಿ ಸಂಸಾರ क्रोधादपि भेतव्यम् श्री रामकृष्णः संसारे केवलं कामात् भीतिः अपर्याप्ता क्रोधादपि भीतिः भवेत् कोपि इच्छा प्रतिबंधः आगच्छति चेत् सपदि क्रोधः भवति मास्टरः यदा अहं भोजनं कुर्वन् भवामि तदा एकैकवारं एक मार्जारः मम पर्णात् मीनम् आक्रष्टुं स्वस्य पादं प्रसारयति अहं तस्मै किमपि न करोमि खुद करनम संसारिने आवश्यकम संन्यासीने न श्री हा किमर्थम तथा कदाचित तस्मयि चपेटी काम दे ही दोषह न भवति संसारिना खुद करनियों किंतु विषं न वमनीयं सः उद्देशपूर्वकं कस्मै अपि उपद्रवं न कुर्यात् किन्तु शत्रुभ्यः त्रातुं कुपितः इव भवेत् नो चेत् शत्रवः उपद्रवं यच्छन्ति किन्तु सन्यासिने फूत्कारकरणस्य आवश्यकता न भवति कश्चन भक्तः भो महाशय संसारे विद्यमानेन भगवत्साक्षात्कारं प्राप्तुं भृशं कठिनम् इति भासते भवता यदुच्यते तत् कति जनाः अनुष्ठातुं शक्नुयुः श्रीरामकृष्णः किमर्थम् अनुष्ठातुं न शक्यते प्रतापसिंहः इति कश्चन डेप्यूटी मेजिस्ट्रेटः अस्ति सः महान् पुरुषः दानी ध्यानी भगवद्भक्तः च इतोपि बहवः गुणाः सन्ति तस्मिन् निश्चयेन मया यदुक्तं तत् अनुष्ठातुं निश्चयेन शक्यते